नमः सर्वेभ्यः। अस्माकं व्याकरणवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति स्थानिवत् भावः इति विषयः अनुवर्तते। अत्र सूत्रमस्ति स्थानिवत् आदेशो अनल्विदौ इति सूत्रं। तर्हि सूत्रं वयं पश्यामः चेत् स्थानिवत् भवति आदेशः स्थानिवत् भवति इति सामान्यनियमः। यत्र कुत्रापि आदेशः अस्ति सः आदेशः स्थानिवत् भवति। इत्युक्ते स्थानीनि ये धर्माः सन्ति, गुणाः सन्ति, ते सर्वे अपि आदेशे अपि भवन्ति इति अर्थः। परन्तु यत्र कश्चन विधिः अस्ति तत्र आदेशानन्तरं स्थानी अस्ति, स्थानिनः स्थाने आदेशः, आदेशानन्तरं कश्चन विधिः अस्ति, सः विधिः स्थानिनि यः अल्वर्णः अस्ति तम् आश्रित्य प्रवर्तते चेत् तदानीम् आदेशः स्थानिवत् न भवति। अलाश्रितविधिः अस्ति चेत् स्थानिवत् न भवति। अन्यत्र सर्वत्र तु स्थानिवत् भावः भवति एव इति अत्र सूत्रार्थः। तत्र स्थानिवत् आदेशो अनल्विदौ इत्यत्र वयं पश्यामः चेत् तत्र स्थानिवत् भावः विधीयते। यत्र स्थानिवत् भावः अपेक्षितः सर्वत्र स्थानिवत् भावः विधीयते। अल् विधिः अस्ति चेत् स्थानिवत् भावः न भवति इति निषेधः अपि अस्ति। अत्र अतिदेशसूत्रम् अपि अस्ति, यतोहि स्थानीनि ये धर्माः सन्ति तेषाम् अध्यारोपः भवति आदेशे, अतः अधिदेशसूत्रमपि अस्ति। यतोहि स्थानिवत् भवति इति वदामः खलु, वत् प्रत्ययः इति वदामः चेत् तत्र सिमिलर् इत्यस्मिन् अर्थे अस्ति, अतः तत्र अतिदेशसूत्रम् इत्यपि अस्ति। अनन्तरं परिभाषासूत्रमपि अस्ति। यत्र विधिः अस्ति तत्र विधिः अल्विधिः वा अनल्विधिः वा इति सर्वं परिशील्य स्थानिवत् भवति वा न वा इति तत्सर्वं ज्ञातुम् अत्र परिभाषासूत्रमपि अस्ति। विधिसूत्राणां सहायं करोति स्थानिवद्भावेन इति कृत्वा अत्र स्थानिवत् आदेशो अनल्विदौ इति सूत्रमस्ति। तर्हि अत्र काशिकायाम् अत्र उक्तमस्ति कुत्र कुत्र स्थानिवद्भावः भवति इति चेत् तत्र स्थानी धातुः अस्ति चेत् आदेशः अपि धातुः भवति, स्थानिवद् भवति। स्थानी धातुः चेत् आदेशः अपि धातुः। स्थानी अङ्गं चेत् आदेशः अपि अङ्गं। स्थानी प्रत्ययः कृत् वा भवतु, तद्धितः भवतु, सुप् वा भवतु, तिङ् वा भवतु, यः कोऽपि प्रत्ययः भवतु तर्हि आदेशः अपि प्रत्ययः भवति। स्थानी अव्ययं चेत् आदेशः अपि अव्ययं भवति। स्थानी पदं चेत् आदेशः अपि पदं भवति इति तत्र सामान्यतया एते धर्माः एव भवन्ति। स्थानीनि एते मूलधर्माः भवन्ति, स्थानीनि ते धर्माः आदेशे अपि भवन्ति इति कृत्वा सामान्यतया आदेशः स्थानिवद् भवति इति उक्तम्। इत्युक्ते यत्र कुत्रापि स्थानिवद्भावस्य चिन्तनं वयं कुर्मः विधिसूत्रस्य प्रसङ्गे, विधिसूत्रं नास्ति चेत् क्लेशः नास्ति, स्थानिवद्भावः भवति इति उक्त्वा वयम् अग्रे गच्छामः। परन्तु यत्र विधिसूत्रं वर्तते तदानीम् अस्माभिः कालत्रयं कल्पनीयं भवति। कालत्रयं कल्पनीयं, सर्वत्र कालत्रयं कल्पयामः चेत् कुत्रापि क्लेशः न भवति, कुत्रापि दोषः न भवति। एवं रीत्या एव सर्वत्र चिन्तयामः चेत् स्थानिवद्भावः सरलः विषयः अस्ति। एवं न कुर्मः चेत् तत्र भ्रमात्मकं भवति इति कृत्वा अत्र कृपया एवं चिन्तयन्तु। अत्र कालत्रयं वर्तते। प्रथमतया अस्माभिः अवगन्तव्यम् अत्र अस्मिन् प्रसङ्गे स्थानिकः प्रथमकाले स्थानी अस्ति। तत्र कश्चन स्थानी वर्तते, तस्य स्थाने कश्चन आदेशः वर्तते। आदेशार्थं तत्र मूलस्थानी कः, अनन्तरं मूल आदेशः कः, मूल आदेशे किं सूत्रमस्ति, केन सूत्रेण मूल आदेशः जातः। इदानीं तृतीयकाले कश्चन विधिः अस्ति, तत्र विधानार्थं तत्र किञ्चित् सूत्रमस्ति, तत्र तेन सूत्रेण अपि तत्र आदेशः भवति। इत्युक्ते तत्र मूल आदेशस्य स्थाने आदेशः भवति। इत्युक्ते अत्र अस्माकं चिन्तनार्थं स्थानी आदेशः इत्युक्ते मूल अवस्थायामेव स्थानी आदेशः इति वदामः। विधिसूत्रस्य विषये स्थानी आदेशः इति तु वयम् अवगच्छामः, अतः पृथक्तया स्थानी आदेशः इति तत्र अस्माकम् अवधानं नास्ति। स्थानी आदेशः तत्रापि अस्ति एव। तत्र विधिसूत्रे अस्माकम् अवधानं कुत्र भवेत्
तत्र विधिसूत्रम् अल्विधिः वा न वा इति ज्ञातुं तत्र सूत्रम् अस्माभिः परिशीलनीयं भवति। सूत्रे निमित्तानि कानि इति अस्माभिः चिन्तनीयानि। तत्र निमित्तेषु अल्वर्णः अस्ति वा, यथा जलादिः इति अस्ति, जलादि प्रत्यये परे एतादृशकार्यं भवति। जलन्तधातुः अस्ति चेत् एतादृशकार्यं भवति। हलादिप्रत्ययः अस्ति चेत् एवं भवति। अजादिप्रत्ययः अस्ति चेत् एवं भवति। अजन्तधातुः अस्ति चेत् एवं भवति इति एवं रीत्या तत्र वर्णम् आश्रित्य निमित्तम् अस्ति वा सूत्रे, विधिसूत्रे तृतीयकाले इति वयं प्रथमतया पश्यामः। निमित्तम् अलाश्रितनिमित्तम् अस्ति वा इति पश्यामः। तादृश अल्वर्णः स्थानिनी एव अस्ति, आदेशे नास्ति। तादृशजलादित्वं स्थानिनी अस्ति, आदेशे नास्ति। अथवा तादृश अजादित्वं प्रत्यये स्थानिनी अस्ति, आदेशे नास्ति। अथवा तादृश हलादित्वं स्थानिनी अस्ति, आदेशे नास्ति। तर्हि इदानीं विधिसूत्रस्य प्रवर्तनार्थं स्थानिनी यः धर्मः अस्ति सः धर्मः आदेशे यदा वयम् अध्यारोपयामः तदानीमेव तत्र विधिसूत्रस्य कार्यं प्रवर्तते इति वयं तादृश अवस्थां यदा वयं प्राप्नुमः तदानीं वयं वदामः इदानीं तत्र विधिसूत्रस्य निमित्तेषु अलाश्रितवर्णः वर्तते, सः वर्णः स्थानिनी एव अस्ति, आदेशे नास्ति इति कृत्वा अयं विधिः अल्विधिः अस्ति, अल्वर्णम् आश्रित्य प्रवर्तते। यदा वयं स्थानिवद्भावं कुर्मः तदानीं सः विधिः भवितुम् अर्हति, परन्तु तत्र अलाश्रितः विधिः अस्ति इति कृत्वा तत् कार्यं न भवति। तद् विधिसूत्रं किमपि वदति खलु, तत् कार्यं न भवति, यतोहि अलाश्रितधर्मः अस्ति। तर्हि अस्माकं कालत्रयं वर्तते। प्रथमकाले स्थानी, तत्र स्थानी अस्ति प्रथमकाले। द्वितीयकाले तस्य स्थाने कश्चन आदेशः अस्ति केनचित् सूत्रेण। तृतीयकाले कश्चन विधिः अस्ति। तत्र विधिसूत्रे निमित्तानि कानि, निमित्तेषु अल्वर्णः अस्ति वा, तादृश अल्वर्णः स्थानिनी अस्ति परन्तु आदेशे नास्ति वा इति तावत् वयं पश्यामः चेत् वयम् अवगच्छामः अयं विधिः अल्विधिः इति अवगच्छामः। यत्र तृतीयकालसूत्रमेव नास्ति तदानीं स्थानिवद्भावः भवति एव। यदि तृतीयकाले विधिसूत्रमेव नास्ति चेत् तदानीं स्थानिवद्भावः भवति वा न वा इति विशेषपरिशीलनस्य आवश्यकता नास्ति, यतोहि सर्वत्र स्थानिवद्भावः भवति एव। धातुः अस्ति चेत् आदेशः अपि धातुः, अङ्गमस्ति चेत् आदेशः अपि अङ्गम्। अत्र विशेषचिन्तनस्य आवश्यकता नास्ति। परन्तु तृतीयकाले विधिसूत्रम् अस्ति चेत् तादृशविधिसूत्रं प्रवर्तते वा न वा, तादृशविधिसूत्रं प्रवर्तनीयं वा न वा इति यदा वयं चिन्तयामः तस्मिन् प्रसङ्गे तत्र चिन्तनीयम् अलाश्रितविधिः अस्ति वा न वा इति। अलाश्रितविधिः अस्ति चेत् तादृशकार्यं न भवति, तादृशकार्यं निषिद्धं वर्तते इति तावत्पर्यन्तम् अस्माभिः गतवर्गे प्राप्तम्। अपि च तत्र एकम् उदाहरणम् अपि अस्माभिः दृष्टम्। अर्धधातुकसेड्वलादेः इत्यस्य सूत्रस्य विषये चिन्तनं कृतम्। आर्धधातुकप्रत्ययः वलादिः अस्ति चेत् तस्य इडागमः भवति इति उक्तम्। अस्मिन् सूत्रे वलादिः इति उक्तम्। वलादिः इति अल्वर्णः आदौ, अल् इत्युक्ते सर्वे वर्णाः, तर्हि वल् प्रत्याहारस्य वर्णः अपि अल् एव इति कृत्वा वलादिः आर्धधातुकप्रत्ययः वर्तते चेत् तस्य इडागमः भवति इत्यत्र उक्तम्। तर्हि इदानीं वयं पश्यामः चेत् तत्र एकम् उदाहरणमस्ति। लिक् इति धातुतः त्वाप्रत्ययः विधीयते। लिक् धातुतः त्वाप्रत्ययः विधीयते। त्वाप्रत्ययः वलादिः अस्ति, अतः इडागमः भवति अर्धधातुकसेड् वलादेः इत्यनेन लिखित्वा इति रूपं लभ्यते। तत्र क्लेशः नास्ति, तत्र अधिकचिन्तनस्य आवश्यकता नास्ति। लिखित्वा इति रूपं लभ्यते, क्लेशः नास्ति। परन्तु इदानीं तत्र उपसर्गपूर्वकः उपसर्गपूर्वकः लिक् धातुः अस्ति चेत् तदानीं वयं जानीमः उपसर्गपूर्वकः अस्ति चेत् तदानीं त्वाप्रत्ययस्य स्थाने ल्यबादेशः भवति इति तु वयं जानीमः। तर्हि लिक् योगः त्वा इत्यस्मिन् प्रसङ्गे तत्र ल्यबादेशः भवति। तर्हि ल्यप् इति आदेशे य इति अवशिष्यते।
य इति अवशिष्यते। तर्हि इदानीं वयं पश्यामः चेत् अस्माकं स्थाने आसीत् त्वा इति प्रत्ययः, तस्य प्रथमकाले स्थाने अस्ति त्वा इति प्रत्ययः, द्वितीयकाले आदेशः अस्ति ल्यप् इति आदेशः, तत्र य इति अवशिष्यते। तर्हि त्वा प्रत्यये बहवः धर्मः सन्ति, यथा कित्वम्, अपि च तकारादित्वं, जलादित्वम् इति बहवः धर्माः सन्ति। एतेषु धर्मेषु किं किं भवितुम् अर्हति ल्यप् प्रत्यये इति अस्माभिः चिन्तनीयं। तर्हि तत्र कित् आदेशः तु स्थानिवद् भवति। स्वाप्रत्ययः कित् इति कृत्वा ल्यवादेशः अपि कित् अस्ति। स्वाप्रत्ययः जलादिः, स्वाप्रत्ययः तकारादिः, तादृशधर्मः तु अल्वर्ण आश्रितधर्मः इति कृत्वा तादृशधर्मः तु ल्यप् प्रत्यये न भवति, तादृशधर्माः न भवन्ति ल्यप् प्रत्यये। तर्हि इदानीं विलिक्योगः य इति प्रसङ्गे पूर्वं लिक्योगः त्वा इत्यत्र इडागमः जातः, तत्र इडागमः जातः। एवम् अत्रापि आर्धधातुकस्य एड् वलादेः इति सूत्रं तृतीयकाले अस्ति। तृतीयकाले तत्र आर्धधातुकस्य एड् वलादेः इति सूत्रं वदति वलादिः आर्धधातुकप्रत्ययः इति। तत्र निमित्तं किं, वलादिः भवेत्, आर्धधातुकप्रत्ययः भवेत् इति निमित्तद्वयं वर्तते अस्मिन् सूत्रे। एतेषु निमित्तेषु अथवा एतयोः निमित्तयोः मध्ये तत्र कश्चन अल्वर्णः अस्ति, वल् इति अल्वर्णः अस्ति। तादृश अल्वर्णः स्थानिनी भवेत्, परन्तु आदेशे न भवेत्। तर्हि इदानीं वल् प्रत्याहारस्य वर्णः तु स्थानिनी अस्ति, स्थानी अस्ति त्वा इति प्रत्ययः। त्वा इत्यत्र वलादिः अस्ति खलु, त्वा इति प्रत्ययः वलादिः अस्ति, परन्तु ल्यप् इति तु वलादिः नास्ति, य इति वलादिः नास्ति, यकारः वलादिः नास्ति। तर्हि इदानीं स्थानिनी यः वलादित्वम् अस्ति त्वा प्रत्यये, तकारः वलादिः अस्ति इति कृत्वा वलादित्वं त्वा प्रत्यये अस्ति। तादृशवलादित्वं य इति ल्यवादेशे अध्यारोपयितुं शक्यते वा स्थानिवद्भावेन इति चेत् न शक्यते, यतोहि अल् विधिः अस्ति। आर्धधातुकस्य एड् वलादेः इति अल् विधिः अस्ति, यतोहि तत्र निमित्तमस्ति वलादिः। तादृशवल् आदिः, वल् प्रत्याहारस्य वर्णः आदौ त्वा प्रत्यये अस्ति, ल्यब् आदेशे नास्ति, परन्तु अध्यारोपयामः चेत् आर्धधातुकस्य एड् वलादेः इति प्रवर्तयितुं शक्यते, परन्तु अत्र अलाश्रितविधिः इति कृत्वा अध्यारोपयितुं न शक्यते इति कृत्वा विलिक्योगः य इत्यत्र इडागमः न भवति। यद्यपि त्वा प्रत्यये लिखित्वा इत्यत्र इडागमः अस्ति, परन्तु विलिख्य इत्यत्र इडागमः नास्ति, यतोहि स्थानिवद्भावेन प्राप्तुं न शक्नुमः, यतोहि अल् विधिः अस्ति। अतः विलिख्य इति एव रूपम् इति तावद् अस्माभिः प्राप्तम्। एतावता कोऽपि प्रश्नः अस्ति वा? अस्ति चेत् उच्यताम्। प्रश्नः भवेयुः। सर्वेषां कृते स्पष्टं वा? नमस्ते भगिनी। नमस्कारः भगिनी। तत्र कित् इति धर्मः अलाश्रितधर्मः नास्ति इति वा? किञ्चित् कित्वं कित्वम् इत्संज्ञकवर्णस्य विषये तु अलाश्रितधर्मः इति न स्वीक्रियते इति व्याकरणे अन्यत्र तु स्वीकुर्मः, परन्तु इत्संज्ञकवर्णस्य विषये अलादित्वम् इति न स्वीकुर्मः। तर्हि कित्वं पित्वं सर्वं तत्र भवति। अस्य ज्ञापकं किम् इति चेत् सहर्यपिच्च इति सूत्रमेव ज्ञापकम्। तत्र सिप् प्रत्ययस्य स्थाने लोट् लकारे हि इति आदेशः भवति खलु अनन्ताङ्गानां तिङ् प्रत्ययस्य विषये। लोट् लकारे मध्यमपुरुषे एकवचने सिप् इति प्रत्ययः अस्ति, सिप् प्रत्ययः पित् अस्ति, तर्हि तस्य स्थाने हि इति आदेशः भवति चेत् तत्रापि तत्र पित्वम् अध्यारोप्यते, यतोहि इत्संज्ञकस्य विषये अध्यारोपः अस्ति। अतः हि इति प्रत्ययः अपि पित् एव स्यात्, परन्तु तत्र पित्वं न इष्यते इति कृत्वा
सेहरि अपिच्छ इति उक्तम्, अपित् इति उक्तं खलु तत्र। वस्तुतया यत्र वस्तुतया सूत्रं तु सेहे हि इति एव स्यात्। यदि पित्वम् इष्यते सेहे हि इति वदति चेत् तत्र सिप् प्रत्ययः पित् अस्ति इति कृत्वा हि अपि पित् एव स्यात्, परन्तु तत्र पित्वं न इष्यते इति कृत्वा अपित् इति उक्तं। सेहरि पिच्छ इति सूत्रमेव ज्ञापकं यत् यत्र इत्संज्ञकवर्णस्य धर्मः अस्ति सः धर्मः तु अध्यारोप्यते सानिवद्भावेन, तत्र अल्विधिः इति न स्वीक्रियते। अस्तु अस्तु भगिनी अनिमा अस्मि। आम् आं भगिनि। भगिनी प्रसज्य प्रतिषेधस्य विषये संशयः अस्ति। अत्र प्रथमकाले द्वितीयकाले अत्र त्वप्रत्ययलेप् भवति। अस्मिन् सन्दर्भे स्थानिवत् आदेश अनल्विद तस्य प्रसक्तिः अस्ति वा न वा? स्वप्रत्ययस्य स्थानिवदादेशः इत्यस्य सर्वत्र प्रसक्तिः अस्ति, सर्वत्र स्थानिवदादेशो अनल्विदौ इत्यस्य प्रसक्तिः अस्ति, परन्तु अल्विधिः अस्ति चेत् न भवति। स्थानिनि ये धर्माः सन्ति ते धर्माः आदेशे अपि भवन्ति। यथा अत्र त्वाप्रत्यये कित्वम् अस्ति, तद् कित्वं ल्यप् प्रत्यये अपि भवति। त्वाप्रत्यये प्रत्ययत्वम् अस्ति, ल्यप् इत्यत्रापि प्रत्ययत्वं भवति, सानिवद् भवति, तत् सर्वं सानिवद् भवति, तत्र आटोमेटिक् अस्ति, चिन्तनस्य आवश्यकता नास्ति। आदेशः स्थानिवद् भवति इति विषयः अस्ति। आदेशः स्थानिवद् भवति इति वयं वदामः चेत् तत्र किं किं वयं स्वीकुर्मः इति चेत् धातुत्वं, प्रत्ययत्वं, पदत्वम्, अव्ययत्वम् इति एवं रीत्या एतत् सर्वं तत्र आदेशः स्थानिवद् भवति इत्यनेन वयं स्वीकुर्मः, कित्वं पित्वम् इत्यादि। परन्तु यदा परन्तु यदा विधिसूत्रमस्ति तृतीयकाले तदानीम् अल् विधिः अस्ति चेत् स्थानिवद् न भवति इति प्रसज्य प्रतिषेधः। भागद्वयम् अस्ति वा तस्य सूत्रस्य? भागद्वयमस्ति। आदेशः स्थानिवद् भवति इति प्रथमः भागः, द्वितीयः भागः अल् विधिः चेत् स्थानिवद् न भवति। द्वितीयभागस्य एव प्रसज्य प्रतिषेधः अस्ति। द्वितीयभागस्य एव प्रसज्य प्रतिषेधः अस्ति इति किमर्थं वदति? प्रथमम् आदेशः स्थानिवद् भवति इति अस्ति किल भगिनि, तत्र निषेधस्य कार्यं नास्ति। न, इदानीम् आदेश उपदेशे शिति, आदेश उपदेशे शिति इत्यत्र वाक्यद्वयं कथं भवति? तत्र यत्र शित् नास्ति तत्र वाक्यद्वयं कथं भवति? यत्र एच् अस्ति तस्य आत् भवति, परन्तु निमित्तं शित् अस्ति चेत् न भवति। तर्हि अशिति इत्यत्र केवलं शित् अस्ति चेत् न भवति इत्यत्र एव प्रसज्य प्रतिषेधः इति न वदामः खलु। प्रसज्य प्रतिषेधे विधानमपि अस्ति, निषेधः अपि अस्ति। विधानमपि अस्ति, निषेधः अपि अस्ति। तत्र वाक्यद्वयं भवति। प्रसज्य प्रतिषेधः चेत् वाक्यद्वयं भवति। कथम् अस्ति वाक्यद्वयम्? उपदेशे एजन्तधातोः आत्वं भवति इति एकं वाक्यम्। उपदेशावस्थायाम् एजन्तधातोः आत्वं भवति, तत्र निमित्तं किमपि न अपेक्षितं, किमपि न अपेक्षितम्। एजन्तधातुः अस्ति चेत् आत्वं भवति एव इति प्रथमं वाक्यं। द्वितीयं वाक्यं किम् इति चेत् उपदेशे एजन्तधातोः आत्वं न भवति शिति परे। शित् नास्ति चेत् तद् भवति किल, सो अतः किमर्थं निषेधस्य प्राधान्यम् इति वयं वदामः। किं शित् नास्ति चेत् भवति न अवगतं, पुनः वदतु। निषेधस्य प्राधान्यम् अस्ति चेदेव प्रसज्य प्रतिषेधः भवति किल। आम्, निषेधस्य प्राधान्यम् इति वयं वदामः, परन्तु तत्र विधानमपि अस्ति इति स्मर्तव्यं। विधानमपि अस्ति, निषेधः अपि अस्ति, केवलं निषेधः इति न, विधानमपि अस्ति। यदि विधानमेव नास्ति चेत् तत्र उपदेशे एचः आत्वं भवति इति अपि अस्ति खलु, तत् कार्यमपि अस्ति खलु। अस्तु भगिनि, धन्यवादः। इत्युक्ते सर्वत्र प्रसज्य प्रतिषेधः अस्ति इति वयं वदामः चेत् तत्र
इत्युक्ते यत्र पश्यतु सामान्य उदाहरणम् अब्राह्मणम् आनय इत्यत्र प्रसज्यप्रतिषेधः चेत् कथं वयं वदामः? ब्राह्मणः न भवतु, अन्यः भवति वा न वा, तत्र अस्माकं प्राधान्यं नास्ति। ब्राह्मणः न भवेत् इति अस्माकं प्राधान्यं, ब्राह्मणः न आनेतव्यः। अन्यः आनेतव्यः वा न वा इत्यत्र प्राधान्यं नास्ति। आनयतु वा न आनयतु तत्र क्लेशः नास्ति, आनयति चेत् क्लेशः नास्ति। अहं न वदामि किमर्थम् आनीतवान् इति खलु, किमर्थम् आनीतवान् इति अहं न पृच्छामि, परन्तु ब्राह्मणः न आनेतव्यः इति एव तत्र निषेधस्य प्राधान्यम् अस्ति। यदि ब्राह्मणम् आनयति चेत् तदानीं तत्र क्लेशः भवति, तत्र किमपि कारणमस्ति येन तेन उक्तं यत् ब्राह्मणः न आनेतव्यः इति, अतः ब्राह्मणः न आनेतव्यः। अन्यः आनयति वा न वा इत्यत्र प्राधान्यं नास्ति। एवम् आदेशोपदेशे शिति इत्यत्र तत्र शिति न भवेत् इत्यत्र प्राधान्यं वर्तते, शिति प्रत्यये कार्यं न भवेत्। अन्यत्र भवति न वा इत्यत्र अन्यत्र तु विधिसूत्रम् अस्ति, आदेशोपदेशशिति इति सूत्रमस्ति खलु, सूत्रितं खलु। अतः यथा व्यवहारे वयं वदामः अन्यः आनयति वा न वा इत्यत्र प्राधान्यं नास्ति, आनयतु वा न आनयतु इति वा इति, अत्र तु शास्त्रव्यवहारे तथा न वदामः, आनयतु वा न आनयतु इति न वदामः, यतोहि विधिसूत्रं कृतमस्ति पाणिनिना। अतः उपदेशे एजन्तधातोः आत्वं भवति, अत्र निमित्तं किमपि न अपेक्षितं, सर्वत्र भवति। एजन्तधातुः अस्ति चेत् भवति, परन्तु षित् प्रत्ययः परः अस्ति चेत् न भवति इति एव तत्र विषयः। अवगतं वा? आम्, धन्यवादः। इति कृत्वा तत्र निषेधस्य प्राधान्यम् इति किमर्थं वयं वदामः इति चेत् तत्र ब्राह्मणः न आनेतव्यः इति अस्ति खलु, इति कृत्वा अत्र अन्यम् आनयति वा न वा भवतु नाम, परन्तु ब्राह्मणः न आनेतव्यः इत्यत्र निषेधे प्राधान्यम्। अत्र व्याकरणे साक्षात् निषेधे प्राधान्यम् इति तथा न वक्तुं शक्नुमः। किमर्थं चेत् तत्र विधानमपि अस्ति खलु, उपदेशे एजन्तधातोः आत्वं भवति इति यदा वयं वदामः तत्र विधानमपि अस्ति, विधाने अपि प्राधान्यं वर्तते। वी केनाट् कम्प्लीट्लि इग्नोर् द विधान खलु, तदेव किञ्चित् भ्रमः अभवत्। अतः व्याकरणलोके प्रसज्यप्रतिषेधः इति वयं वदामः चेत् तत्र निषेधे एव प्राधान्यम् इति तथा साक्षात् वक्तुं न शक्नुमः। तदर्थं वयं किं वदामः इति चेत् विधानमपि अस्ति, निषेधः अपि अस्ति इति वदामः, यतोहि तत्र कार्यमपि अपेक्षितं खलु। नो चेत् किमर्थं पाणिनिना आदेशे उपदेशे शिति इति सूत्रं कृतम्? एजन्तधातूनाम् आत्वमपि अपेक्षितं खलु, तत् कार्यमपि अपेक्षितं, निषेधः अपि अपेक्षितः। अस्तु, तर्हि तत्र इत्वस्य विषये इत्वम् अपि अध्यारोप्यते इत्यत्र अस्मिन् उदाहरणे, अस्माकम् उदाहरणे तत्र त्वा इत्यस्य इत्वम् अस्ति, किन्तु आदेशस्य लेप् इत्यस्य अपि इत्वम् अस्ति। नो चेत् अपि इत्वम् अध्यारोप्यते वा? आम्, नो चेदपि तत्र कित्वम् इति यद् अस्ति, यः धर्मः अस्ति स्वाप्रत्यये सः धर्मः अध्यारोप्यते। ल्यप् प्रत्यये कित्वं नास्ति खलु, ल्यप् प्रत्यये लित्वम् अस्ति, पित्वम् अस्ति, परन्तु कित्वं नास्ति। कित्वं नास्ति, किन्तु इत्वम् अस्ति, लित्वं पित्वम् इति तदस्ति न वा? तदपि कित्वम् इति यः धर्मः स्थानिनी अस्ति सः धर्मः अध्यारोप्यते। इत्युक्ते आदेशे इत्वम् अस्ति वा न वा इत्यत्र अस्माकं व्यवधानं अस्माकं चिन्तनं नास्ति, अवधानं नास्ति। अस्माकम् अवधानं स्थानिवद्भावस्य विषये यदा वयं चिन्तयामः तदानीम् आदेशे के धर्माः सन्ति इति न, स्थानिनि के धर्माः सन्ति इत्यत्र एव अस्माकम् अवधानं, यतोहि आदेशः स्थानिवद् भवति खलु। अतः स्थानिनि ये धर्माः ते धर्माः अत्र भवति वा न वा इति एव प्रश्नः। अतः कुत्रचित् न भवति खलु, अतः पृष्टवती। तत्र कुत्रचित् कुत्र न भवति? न तत्र सामान्य रीत्या पृच्छामि चेत् तत्र धातुत्वं सर्वत्र न अध्यारोप्यते तादृशचिन्तने
न धातुत्वं सर्वत्र अध्यारोप्यते। धातुः अस्ति चेत् धातोः स्थाने आदेशः चेत् धातुत्वम् अध्यारोप्यते सर्वत्र। हा, धातुः अस्ति चेत् अध्यारोप्यते, किन्तु तत्र यथा प्रत्ययः अस्ति चेत् कृत् प्रत्ययत्वम् अध्यारोप्यते इति। तत्र तु विषयः भिन्नः अस्ति। अस्तु भगिनि, उत्तरं प्राप्तं। धन्यवादः। इत्युक्ते समीचीनम्। इत्युक्ते ल्यप् इत्यत्रापि इत्वम् अस्ति खलु इति चेत् आम् अस्ति, तत्र अस्माकम् अवधानं नास्ति। तत्र तु तत्र प्रयोजनम् अस्ति वा न वा इति भिन्नवार्ता। ल्यप् प्रत्यये यत् यः पित्वम् अस्ति तस्य प्रयोजनम् अस्ति वा इति चेत् अस्ति, पित्वस्य प्रयोजनम् अस्ति। तत्र ह्रस्वस्य पिति कृति तुक् इत्यनेन तुगागमः भवति खलु। आयोगः गम् योगः ल्यप् इत्यत्र आगत्य इति तुगागमः भवति इति पित्वस्य प्रयोजनम् अस्ति इति। तत्र आदेशे इत्संज्ञकवर्णस्य किमपि प्रयोजनं स्यात्, परन्तु स्थानिनि यः धर्मः तस्य अध्यारोपः भवति। किमर्थं पृष्टवती इत्युक्ते तत्र अग्रे यदा विधिः विधीयते तृतीयकाले तदा तत्र किम् उक्तं, तत्र यत् धर्मः स्थानिनि आसीत् किन्तु आदेशे नास्ति, आदेशे अन्यधर्मः अस्ति चेत् तत् स्थानिनि अध्यारोपयितुं न शक्नुमः। अतः तत्र स्थानिवद् आदेशः न भवति। तत्र कुत्र न आदेशे यः धर्मः अस्ति तत् स्थानिनि अध्यारोपयितुं तद् रिवर्स् न, कुत्रापि न, तथा नास्ति। कुत्र अस्ति तथा? यद्भवती वदति तत्तु रिवर्स् वदति खलु। तत्र विधिसूत्रे यदि कुत्रचित् अलुवर्णः निमित्तरूपेण अपेक्षितः अस्ति, यः केवलं मूलस्थानिनि आसीत् अपि च आदेशे नास्ति, तर्हि स्थानिवत् भावनिषेधकत्वात् अयम् अल्विधिः न भविष्यति इति। अतः तत्र कः प्रश्नः तत्र? इत्युक्ते तत्र विधिसूत्रे कुत्रचित् अल्वर्णः निमित्तरूपेण अपेक्षितः अस्ति निषेधार्थम्। आम्, निषेधार्थं तत्र विधिसूत्रस्य कार्यं न स्यात्। इत्युक्ते स्थानिवत् आदेशो अनल् विधौ इत्यनेन अनल् विधिः इति यदा वयं वदामः तेन वयं निषेधं साधयितुम् इच्छामः। तत्र विधिसूत्रस्य कार्यं न स्यात्, विधिसूत्रस्य कार्यं निषिद्धं स्यात् इति कृत्वा एव तत्र अनल् विधिः इति उक्तम्। अल्वर्णः न भवेत् इति। अल्वर्णः भवति चेत् कार्यं न भवति, न भवति इति। अवगतं खलु? किं, कः क्लेशः? न, तत्र न, पुनः एकवारम् अनन्तरं पठामि भगिनि। तत्र कुत्र अत्र ल्यपादेशस्य विषये स्पष्टता नास्ति वा? अस्ति अस्ति। इत्युक्ते तत्र किं भवति, विलिट् योगः त्वा इत्यत्र त्वा इति तिष्ठति। तत् प्रथमकाले स्थानी अस्ति, कश्चन स्थानी अस्ति, तस्य त्वा इति प्रथमकाले त्वा इति स्थानी अस्ति। इदानीं तत्र विलिक् इति उपसर्गयुक्त धातुं स्वीकुर्मः। विलिक् योगः त्वा इति भवति। तत्र त्वा इत्यस्य कित् भूत्वा त्वा इति एव तिष्ठति। अपि च तत्र विलिक् इत्यत्र लेबादेशः भवति त्वा इत्यस्य स्थाने। विलिक् न, त्वा इत्यस्य स्थाने लेबादेशः भवति, तस्य यकारः एव तिष्ठति। तर्हि तत्र मूलस्थानिनः त्वा इति आसीत्, आदेशस्य द्वितीयकाले या इति भवति खलु। इदानीं तृतीयकाले तत्र विधिः अपेक्षितं। विधिः अस्ति इदानीम् इडागमः इदानीं भवति वा न वा इति प्रश्नः। इदानीं मम प्रश्नः अस्ति, पश्यतु। इदानीं स्थानिवद्भावः एव नास्ति इति चिन्तयतु। इदानीं साक्षात् ल्यप् इति आदेशं दृष्ट्वा तत्र आर्धधातुकसेड्वलादेः भवति वा न वा? स्थानिवद्भावः इत्येव त्यजतु। किमर्थं न भवति? यकारः वल् नास्ति इति तत्र स्मर्तव्यं। सर्वदा यदा अल् विधिः अस्ति चेत् तदानीं साक्षात् सूत्रस्य प्रसक्तिः नास्ति।
साक्षात् सूत्रस्य प्रसक्तिः कदापि न भवति। तदानीं वयं किं चिन्तयामः, ओ अस्तु त्वा प्रत्ययः वलादिः अस्ति, अत्र स्थानिवद्भावेन य इति प्रत्ययः अपि वलादिः अस्ति वा, वलादित्वं स्वीकृत्य इडागमं कर्तुं शक्नोमि वा इति प्रश्नः भवति खलु। इडागमं कर्तुं शक्नोमि वा इति प्रश्नः प्रथमतया भवति मनसि। आर्धधातुकसेड् वलादेः इति स्थानिवद्भावेन प्रसक्तं वा इति प्रश्ने सति तदानीं वयम् आर्धधातुकसेड् एड् वलादेः इति सूत्रं वयं परिशीलयामः। इदानीं वदतु, प्रश्नः कः? इत्युक्ते तत्र द्वितीयकाले एव ज्ञातुं शक्नुमः तत्र यकारः वल् नास्ति, न भवति इति। किन्तु तत्र तृतीयकाले विधिः इदानीम् आर्धधातुकस्य इट् वलादेः इत्यनेन विधिः कस्य स्थाने इत्युक्ते तत्र इदानीं यकारस्य स्थाने या इति इदानीं स्थानी भवति। तथा मा चिन्तयतु, य इति स्थानी भवति इति तथा मा चिन्तयतु। इदानीं स्थानी आदेशे इत्युक्ते आर्धधातुकसेड् वलदेः इत्यस्य कार्यं कथं भवति, कस्य स्थाने भवति, तत् सर्वं मनसि भवति। इदानीं स्थानी स्थानी इति पुनः पुनः वदति चेत् इदानीम् आर्धधातुकसेड् वलादेः इत्यस्य विषये स्थानीयः आदेश तस्य विषये अवधानं मा ददातु, यतोहि तदानीं भ्रमः भवति। इदानीं मूलस्थानी मूलादेशः तत्सर्वं मास्तु। इदानीं कथं चिन्तनीयम् इति चेत् आर्धधातुकसेड् वलादेः इति सूत्रस्य निमित्तानि कानि, तावदेव। वलादित्वम् इति निमित्तम् अस्ति, वलादित्वम् इति वलादित्वम् इति निमित्तम् अस्ति। वलादित्वं तु साक्षात् मूलादेशे नास्ति, परन्तु स्थानिनी अस्ति। अपि च स्थानिनी अध्यारोपयितुं न शक्नुमः। यकार यत्वं स्थानिनी न स्थानिनी न मूल आदेशे अध्यारोपयितुं न शक्नुमः। किमर्थं स्थानी इति वदति? इति भवति आर्धधातुकसेड् वलादेः इति सूत्रस्य स्थानी ल्यप् इति कृत्वा स्थानिनी अध्यारोपयितुं न शक्नुमः इति वदति खलु। तत्र कुत्रचित् पठितवती। न तथा न चिन्तयतु। इदानीं तत्र भ्रमात्मकं भवति यथा भवती वदति। अस्तु, इत्युक्ते तत्र इट् इति आगमः स्थानिनः पूर्वं भवति इति कृत्वा न, इदानीं पुनः भवती वदति इट् इति आगमः स्थानिनः पूर्वं भवति इति। पुनः अत्र स्थानी तत्र भवत्याः मनसि ल्यप् इति अस्ति खलु। परन्तु स्थानिवद्भावस्य प्रसङ्गे स्थानी इति यदा वदति चेत् तत्र प्रथमकाले यः स्थानी अस्ति सः एव स्थानी, द्वितीयकाले यः आदेशः अस्ति सः एव आदेशः। तस्य विषये एव अस्माकं चिन्तनं। विधिसूत्रस्य स्थानी कः, विधिसूत्रस्य आदेशः कः इति भिन्नवार्ता। इदानीं विधिसूत्रस्य स्थानिनः स्थाने मूलस्थानिनः भावं धर्मं तत्र आदेशे स्थानिनी अध्यारोपयामः इत्येवं वदति चेत् तत्र बहु भ्रमात्मकं भवति। अतः तथा मा चिन्तयतु। तर्हि भवती वदति द्वितीयकाले तत्र आदेशस्य द्वितीयकाले एव चिन्तनीयम् इति। तावदेव। द्वितीयकाले प्रथमकाले स्थानिनी यः धर्मः अस्ति सः धर्मः आदेशे अध्यारोपयितुं शक्नुमः न वा, द्वितीयकाले आदेशे अध्यारोपयितुं शक्नुमः वा न इति वयं चिन्तयामः चेत् अध्यारोपयितुं न शक्नुमः। यतोहि वलादित्वम् अल् धर्मः अस्ति, इति कृत्वा न अध्यारोपयितुं शक्नुमः। अतः आर्धधातुकसेड् वलादेः इति सूत्रमेव कार्यं न करोति, तावदेव। कार्यं न करोति तावदेव। इदानीं तत्र कुत्र कार्यं करोति, किं करोति, तत्सर्वं भवत्याः मनसि भवेत्। परन्तु तत्र यदा वदनं भवति तदानीं तत्र पुनः स्थानी पुनः आदेशः इति तत्र विधिसूत्रस्य स्थानी, विधिसूत्रस्य आदेशः, मूलादेशः, मूलस्थानी, तत्र मूलस्थानिनी यः धर्मः अस्ति, विधिसूत्रस्य स्थानिनी अध्यारोपयितुम् एवं वदति चेत् तत्र बहु भ्रमात्मकं भवति। अवगतं खलु? अतः तथा मास्तु। अस्तु, अत्र कालः इत्यस्य को अर्थः भगिनी? समयः न, कालः इति जस्ट् फार् अवर् अण्डर्स्टाण्डिङ्ग्। कालः इत्युक्ते प्रथमसोपाने स्वाप्रत्ययः जातः, द्वितीयसोपाने आदेशः जातः, इदानीं तृतीयसोपाने कश्चन विधिः अस्ति। सोपानम् इति चिन्तयतु, तावदेव। अस्तु, कालः इत्युक्ते समयः इति नास्ति, तत्र प्रक्रियायां प्रथमसोपाने। अस्तु, अथवा साक्षात् प्रथमसोपानम् इति अपि न भवति, कदाचित् पूर्वसोपाने इत्यपि भवति, पूर्वसोपाने उत्तरसोपाने इति तथा। अस्तु, तर्हि इदानीं
अत्र अल् विधिः मीना अस्मि अत्र विलम्बेन आगतवती प्रश्नः अस्ति भगिनि वदामि वा वदतु आर्धधातुकस्य इद्वलादेः इति तत्र पर्याप्तं किल तत् सूत्रमेव त्वान्त त्वा इति प्रत्ययस्य ल्यप् इति आगच्छति इति आर्धधातुकस्य इद्वलादेः पर्याप्तं किल किमर्थं स्थानिवतादेशः अनल्विधौ इति सूत्रम् आवश्यकं भगिनि कुत्र अत्र वा अस्मिन् प्रसङ्गे वा अस्मिन् प्रसङ्गे लिखित्वा इति त्वान्तमस्ति तत्र वि उपसर्गयोजनेन विलिख्य इति इदानीं तत्र आर्धधातुकस्य इद्वलादेः वल् नास्ति तस्मात् इडागमः न भवति सो विलिख्य इति आगच्छति इति तादृशं पर्याप्तं किल आमाम् आमाम् आमां तादृशपर्याप्तं नर्सरी लेवल् मध्ये तादृशं पर्याप्तम् इदानीं ग्राजुयेशन् मध्ये वयं स्मः खलु ग्राजुयेशन् नेक्स्ट् लेवल् लेवल् विलिख्योगः या विलिख्य अस्तु समीचीनं तावदेव इदानीम् अत्र प्रश्नः अस्ति इदानीम् अस्माभिः ज्ञायते स्थानिवतादेशो अनल्विधौ इति एकं सूत्रम् अस्ति स्थानिनि ये धर्माः सन्ति ते धर्माः आदेशे अपि भवन्ति इति वयं जानीमः तर्हि एतत् सूत्रं इदानीम् अत्र प्रश्नः अस्ति स्थानिनि तत्र वलादित्वम् अस्ति तादृशवलादित्वम् आदेशे अध्यारोपयितुं शक्नुमः वा न वा इति चेत् न शक्नुमः अल् धर्मः अस्ति वलादित्वम् अल् धर्मः अस्ति न शक्नुमः तावदेव अत्र किमपि अधिकं नास्ति यथा अस्माभिः पूर्वमेव चिन्तितं त्वाप्रत्यये बहवः धर्माः सन्ति जलादित्वं वलादित्वम् एवं रीत्या प्रत्ययत्वम् इति एवं रीत्या बहवः धर्माः सन्ति एतेषु धर्मेषु ये धर्माः अलाश्रितधर्माः न सन्ति ते सर्वे अपि अध्यारोपयितुं शक्नुमः तर्हि वलादित्वं तु अलाश्रितधर्मः अध्यारोपयितुं न शक्नुमः अतः आर्धधातुकसेड्वलादेः न प्रवर्तते तावदेव आर्धधातुकसेड्वलादेः इति सूत्रे तु वलादित्वम् अपेक्षितं तादृशवलादित्वं तु अध्यारोपयितुं न शक्नुमः इति कृत्वा अयं विधिः अल् विधिः तावदेव अधिकं किमपि नास्ति स्थानिनि अलाश्रितधर्माः ये सन्ति तेषाम् अध्यारोपः न शक्यते आदेशे तावदेव किमपि नास्ति वेरि सिम्प्लि स्टेटेड् स्थानिनि अलाश्रितधर्माः सन्ति चेत् ते धर्माः आदेशे न भवन्ति तावदेव इदानीं तत्र इतोपि स्पष्टीकरणार्थं तृतीयकाले विधिसूत्रम् अस्ति तत्र वलादित्वम् अपेक्षितं तादृशवलादित्वं स्थानिनि अस्ति आदेशे नास्ति इति सर्वं वयं वदामः तावदेव परन्तु सामान्यरीत्या वयं चिन्तनं कुर्मः चेत् स्थानिनि अलाश्रितधर्माः ये सन्ति तेषाम् अध्यारोपः आदेशे न शक्यते तावदेव अस्तु अस्तु तर्हि इदानीम् अग्रे गच्छामः तर्हि इदानीं तत्र अस्तु सरस्वती भगिनी पठितुमिच्छति वा एतादृशस्य चिन्तनं सर्वत्र करणीयम् इति भगिनी मम कनेक्षन् अद्य स्थिरं नास्ति अतः बहु श्रोतुमपि सम्यक् रीत्या न शक्नोमि अहम् अद्य ब्रेक् भवति मम द्विवारम् अहं प्रयत्नं कृतवती पुनः ब्रेक् भवति अतः केवलं शृणोमि अद्य नास्ति चिन्ता अस्तु भगिनि कृपया म्यूट् करोतु अस्तु तर्हि इदानीं तत्र किं लक्ष्मी भगिनी पठतु आं भगिनी पठामि एतादृशं चिन्तनं सर्वत्र करणीयं शास्त्रे अयम् अल् विधिः चतुर्प्रकारकः इति उच्यते स्थानिवतादेशो अनल् विधौ इति सूत्रे अल् विधिः इति एकः समासः सः च समासः चतुर्भिः प्रकारैः विग्रहवाक्यं कर्तुं शक्यते अला विधिः तृतीया तत्पुरुषः अलः विधिः पञ्चमी तत्पुरुषः अलः विधिः षष्ठी तत्पुरुषः अलि विधिः सप्तमी तत्पुरुषः इत्युक्ते अल् विधौ प्रथमः अल् द्वारा कार्यं द्वितीयः अल् वर्णात् परं कार्यं तृतीयः अल् वर्णस्य स्थाने कार्यं स्वयं स्थाने चतुर्थः अल् वर्णात् पूर्वं कार्यं
उदाहरणानि 4 अपि दास्यन्ते, परन्तु मनसि एतावदेव बोध्यं यत् विधिसूत्रे यदि कुत्रचित् अल् वर्णः निमित्तरूपेण अपेक्षितः अस्ति, यः केवलं मूलस्थानिनि आसीत् अपि च आदेशे नास्ति, तर्हि स्थानिवत् भावनिषेधकत्वात् अयम् अल् विधिः न भविष्यति। अत्र अस्मिन् सूत्रे स्थानिवत् आदेशो अनल् विधौ इत्यस्मिन् सूत्रे अल् विधिः इत्यस्य समासः चतुर्भिः प्रकारैः कर्तुं शक्नुमः इति उच्यते। अत्र अलाविधिः इति तृतीय तत्पुरुषः, अलः विधिः इति पञ्चमी तत्पुरुषः, अलः विधिः षष्ठी तत्पुरुषः, अलिविधिः इति सप्तमी तत्पुरुषः च समासरूपेण कर्तुं शक्यते। तर्हि एतादृशम् अर्थः स्यात् यथाक्रमम् अलाविधिः इति वदामः चेत् वर्णेन अल् द्वारा इत्युक्ते वर्णेन कार्यम् इति अर्थः। यत्र पञ्चमी तत्पुरुषः अस्ति अल् वर्णात् परं कार्यम् इति अर्थः। षष्ठी तत्पुरुषस्य अर्थः स्यात् अल् वर्णस्य स्थाने इत्युक्ते स्वयं स्थाने स्यात् अत्र। अपि च सप्तमी तत्पुरुषः यत्र अस्ति तत्र अल् वर्णात् पूर्वकार्यम् इति अर्थः स्यात्। तर्हि अत्र यत्र उदाहरणानि 4 अपि अग्रे दास्यन्ते। केवलं एतत् मनसि स्थापनीयं यत् यत्र कुत्रापि विधिसूत्रे इत्युक्ते तृतीयं सूत्रे वर्णनिमित्तिककार्यं निमित्तरूपेण अस्ति चेत् अपि च तादृशनिमित्तरूपेण यत् वर्णकार्यम् अस्ति तत् मूलस्थानिनि आसीत् किन्तु आदेशे नास्ति, तर्हि तादृशविधिः स्थानिवत् आदेशो अनल् विधौ इति सूत्रेण न भवति इति अत्र वदतु भगिनि। वर्णकार्यम् इति मा वदतु। वर्णाश्रितकार्यं वर्णाश्रितकार्यं निमित्तरूपेण यदि अस्ति विधिसूत्रे, तर्हि तादृश वर्णाश्रितकार्यं मूलस्थानिनि अस्ति किन्तु आदेशे नास्ति चेत् सः विधिः न भवति। स्थानिवत् आदेशो अनल् विधिः अनल् विधौ इति सूत्रेण विधिः न भविष्यति इति स्मर्तव्यम् इति अस्मिन् परिच्छेदे उक्तमस्ति। सम्यक्। तर्हि अत्र सम्यक् भगिनि, समीचीनतया उक्तवती। तर्हि तत्र स्थानिवत् आदेशो अनल् विधौ इत्यत्र अनल् विधौ इत्यत्र न अल् विधिः अनल् विधिः इति नै तत्पुरुषसमासः खलु। तर्हि अनल् विधिः, तर्हि अल् विधिः इति समासः। अल् विधिः इति समासः, न अल् विधिः अनल् विधिः। अल् विधिः इत्यत्र कीदृशसमासः इति प्रश्ने सति तत्र 4 प्रकारैः अस्माभिः विग्रहवाक्यं कर्तुं शक्यते। तर्हि तत्र तृतीया तत्पुरुषसमासः भवितुमर्हति, पञ्चमी तत्पुरुषसमासः भवितुमर्हति, षष्ठी तत्पुरुषसमासः भवितुमर्हति, सप्तमी तत्पुरुषसमासः भवितुमर्हति। तर्हि अलाविधिः इति चेत् तृतीया, अलः विधिः इति चेत् पञ्चमी, अलः विधिः इति चेत् पुनः षष्ठी, अलिविधिः इत्युक्ते सप्तमी। इदानीं तृतीया तत्पुरुषः समासः अलाविधिः इति वयं वदामः चेत् तत्र अल् द्वारा कार्यम्, एतत् सर्वम् उक्तवती भगिनी? अल् द्वारा कार्यम्? आं भगिनी उक्तवती। अस्तु, तर्हि तत्र अलाविधिः इत्यत्र तृतीया इति वयं वदामः चेत् इत्युक्ते अत्र पश्यतु, तृतीया तत्पुरुषसमासः इत्यत्र अला इति अस्ति, पञ्चमी इत्यत्र अलः इति अस्ति, षष्ठी इत्यत्र अलः, सप्तमी इत्यत्र अलि। अलि इत्यत्र सप्तमी इत्युक्ते तत्र व्याकरणशास्त्रे सप्तमी इत्यस्य कः अर्थः? सप्तमी इत्यस्य पूर्वकार्यम् इति अर्थः। तर्हि अलिविधिः इत्युक्ते तत्र अल्वर्णात् पूर्वं कार्यम् इति अर्थः। अल्वर्णात् पूर्वं कार्यम्। अनन्तरं तृतीया अस्ति चेत् द्वारा इत्यर्थः, अल् द्वारा।
तत्र तृतीया इति तृतीयविभक्तिः कुत्र भवति अस्माकं? स्तोः शुनश्चुः। स्तोः शुनश्चुः। तत्र तृतीया इत्यस्य कः अर्थः? तृतीया इत्यस्य प्रथममपि स्यात् परमपि स्यात् इति अर्थः। संयोगे इति अर्थः खलु? संयोगे, सत्यम्। अत्र तृतीया इत्युक्ते तत्र द्वारा इति अर्थः। इत्युक्ते कथञ्चित् पूर्वं वा भवतु परं वा भवतु कथञ्चित् तृतीया द्वारा अल् द्वारा कार्यम् इति तृतीया इत्यस्य अर्थः। पञ्चमी इत्युक्ते कः अर्थः? परकार्यम्। अत्र अलः विधिः, अलः इति पञ्चमी इति चेत् अल् वर्णात् परं कार्यं, पञ्चमी इत्यस्य परकार्यम्, अतः अल् वर्णात् परं कार्यम्। अलः इति षष्ठी अस्ति चेत् स्थानी खलु, तर्हि अलः स्थाने कार्यम् इति एवं रीत्या तत्र विग्रहवाक्यम् अस्माभिः कर्तुं शक्यते। तर्हि एतत् किमर्थम् अत्र उक्तं, चतुर्भिः प्रकारैः विग्रहवाक्यम् इति किमर्थम् उक्तम् इति चेत् स्थानिवत् आदेशो अनल् विधौ इत्यत्र अल् विधिः इत्यस्य उदाहरणं किं किं भवितुम् उदाहरणानि कानि अत्र भवितुम् अर्हन्ति इति चेत् तत्र कथं निर्णयः क्रियते इति चेत् तत्र समासस्य आधारेण अल् वर्णस्य पूर्वं वा भवतु परं वा भवतु, अल् वर्णस्य स्थाने वा भवतु अथवा अल् वर्णद्वारा कथञ्चित् कार्यं वा भवतु, सर्वत्र स्थानिवत् आदेशो अनल् विधौ इति सूत्रस्य क्षेत्रं वर्तते, कार्यक्षेत्रं वर्तते। तत्तत् प्रकारस्य विषये उदाहरणं किम् इति अग्रे वयं पश्यामः। एतावता प्रश्नः वा? अत्र उदाहरणं पश्यामः चेत् इतोपि स्पष्टता जायते। अस्तु, तर्हि इदानीं अस्तु, तत्र प्रथम उदाहरणं तत्र शोभा भगिनी पठतु। सम्प्रति। आं भगिनि। सम्प्रति स्थानिवदादेशो नल्विधौ इति सूत्रे अल्विधिः इति समासस्य चतुर्णां विग्रहवाक्यानां कृते एकैकस्य दृष्टान्तः दीयते। एकस्य दृष्टान्तः दीयते। प्रथमम् अला विधिः इति तृतीया तत्पुरुषः। यदि स्थानि घटित अल् वर्णस्य द्वारा कश्चन विधिः कार्यः तृतीयकाले, तर्हि स्थानिनः स्थाने यः आदेशः आगतः द्वितीयकाले सः आदेशः स्थानिवद्भावं न प्राप्नोति। अत्र बोध्यं यत् द्वारा नाम स च वर्णः कार्यं प्रति निमित्तम्, किन्तु अपरेषु त्रिषु वक्ष्यमाणेषु दृष्टान्तेषु अयं वर्णः निमित्तं नास्ति किम्? अस्ति एव। तर्हि अत्र अलाविधिः नाम द्वारा इत्यस्य कथनेन कः अर्थः? अर्थः एवं यत् निमित्तं सत्यपि तद्वारा पूर्वकार्यं न, परकार्यं न, अपि च स्वयं स्थानी न, अपि तु कथञ्चित् अन्यरीत्या निमित्तं, यथा कार्यस्थलात् दूरं भूत्वा निमित्तम्। अस्य च उदाहरणम् अत्र उच्यते। इदानीं तत्र अलाविधिः इत्युक्ते अल् द्वारा कार्यम् इति विग्रहवाक्यं तत्र। तर्हि तत्र तृतीया तत्पुरुषः। इदानीं यदि स्थानि घटित अल् वर्णस्य द्वारा, स्थानि घटित, यत् स्थानि घटितः अल् वर्णस्य द्वारा कश्चन विधिः कार्यः इत्युक्ते तेन द्वारा कश्चन विधिः करणीयं भवति। इत्युक्ते अस्माकं उदाहरणे तृतीयकाले इति यत्र विधिः भवति, तर्हि स्थानिनः स्थाने यः आदेशः आगतः द्वितीयकाले, इत्युक्ते पूर्वम् आदेशः आगतं, स्थानी आसीत्, तस्य स्थाने कश्चन आदेशः आगतः, तदा सः आदेशः स्थानिवद्भावं न प्राप्नोति। अस्तु, तत्र अल् वर्णस्य विशेषः। इदानीं यदि स्थानिघटित अल् वर्णस्य द्वारा कश्चन विधिः कार्यः चेत् तर्हि तत्र अल् वर्णस्य द्वारा इति अस्ति, अतः तत्र सूत्रे तु अनल् विधौ इति अस्ति। अल् वर्णस्य
प्रसक्तिः अस्ति चेत् स्थानिवद्भावः न प्राप्नोति इति, सः आदेशः स्थानिवद्भावं न प्राप्नोति इति भवति। अत्र बोध्यं यत् द्वारा नाम स च वर्णः कार्यं प्रति निमित्तं, किन्तु तत्र यथा तत्र स्तोश्चुनश्चुः इत्यस्मिन् सूत्रे श्चुना इति तृतीया विभक्त्यां भवति। तेन इदानीं सूचितं यत् तत्र कार्यं तेन द्वारा भवति इति। तत्र पूर्व वा परं वा इति यत्र कुत्रापि भवेत्, किन्तु तेन द्वारा भवति इति। किन्तु अपरेषु त्रिषु अस्तु, तत्र अग्रे वयं पश्यामः, अग्रे ये उदाहरणानि आगच्छन्ति ते तत्र निमित्तं नास्ति किम् इति प्रश्ने सति अस्ति एव, तत्रापि अलाविधिः तत्रापि कार्यं किं निमित्तं नास्ति किम् इत्युक्ते अस्ति एव। तर्हि अत्र अलाविधिः नाम द्वारा इति कथनेन अर्थः कः इति, तत्र अर्थः एवं यत् निमित्तं सत्यपि तद्वारा पूर्वकार्यं न परकार्यं न अपि च स्वयं स्थानी न, अपि तु कथञ्चित् अन्यरीत्या निमित्तम् इत्युक्ते तत्र इदानीं श्चुना इति अस्ति चेत् तत्र पूर्वं वा परं वा इति न, किन्तु तत्र मुख्यांशः तु, अपि च स्वयं स्थानी इति अपि न, मुख्यांशः तु कथञ्चित् अन्यरीत्या निमित्तं भवति इति। यथा कार्यस्थलात् दूरं भूत्वा निमित्तम्, इदानीं तत्र कार्यस्थलात् यत्र कार्यं भवति तस्मात् दूरं भूत्वा अपि निमित्तं भवति इति, तत् कथं भवति इति अग्रे उदाहरणरूपेण उच्यते। सम्यक्, बहु सम्यक् भगिनि। तर्हि अल् इति अल् वर्णः कुत्र भवेत्? अल् वर्णः इदानीं स्थानिवत् आदेशः अनल् विधौ, आदेशे अल् वर्णः न भवेत् इति वा? न न न न, आदेशे न। इदानीं मम प्रश्नः भिन्नः। मम प्रश्नः अल् वर्णः, इदानीम् अत्र चतुर्भिः प्रकारैः समासस्य विग्रहवाक्यस्य विषये चिन्तनं वयं कुर्मः खलु। तर्हि इदानीं तत्र अलाविधिः, अलहविधिः, अलहविधिः, अलिविधिः इति तादृश अल् वर्णः कुत्र भवेत्? तत्तु स्थानिनि भवेत्। उत्तमं। स्थानिनि, तत्र त्वा प्रत्यये अल् वर्णः भवेत्। इदानीं तत्र पश्यतु, इदानीम् अत्र वदतु स्थानिनि। इदानीं तत्र आर्धधातुकसेड्वलादेः इति सूत्रस्य चिन्तनम् अस्माभिः कृतं। विलिक्योगः ल्यप्, विलिक्योगः त्वा, विलिक्योगः ल्यप्। इदानीं तत्र अल् वर्णः कः अस्माकं प्रसङ्गे? द्वितीयसोपाने तत्र प्रथमः नास्ति न, प्रथम इदानीम् अल् वर्णः स्थानिनि भवेत् इति उक्तवती खलु? तत्र त्वा इति अल् वर्णः भवति, स्थानि स्थानि स्थानिनि। न न, त्वा इति न, केवलं तकारः। यतोहि आर्धधातुकसेड्वलादेः इत्यत्र वलादित्वम् उक्तं खलु, आदौ वल् भवेत् इति, ता इति भवति। अपि च आदेशानन्तरं तत्र या इति भवति। इदानीं तत् त्यजतु। इदानीं स्थानिनि तकारः इति यः वर्णः सः एव अल् वर्णः अस्ति। आम् आम्। इदानीम् अत्र अस्माकं आर्धधातुकसेड् बलादेः इति सूत्रेण अत्र किं कार्यमस्ति? तत्र इदानीम् अलाव् इति स्वीकुर्मः चेत् वा? इदानीं न, इडागमः भवति इति उक्तं खलु। इदानीं ल्यप् प्रत्ययस्य इडागमः भवति चेत् इडागमः कुत्र भवेत्? लेप् प्रत्ययस्य भवति चेत् इडागमः य इत्यत्र भवेत्। य इत्यत्र भवेत् वा य इत्यस्मात् पूर्वं भवेत् वा? पूर्वम् इत्यस्य पूर्वं भवेत्। यतोहि आगमः, अतः तत्र इदानीं तृतीया अस्ति इति कृत्वा यत्र कुत्रापि भवेत्।
इदानीं लिक् योगः त्वा इत्यत्र तकारः वलादिः अस्ति, तस्मात् पूर्वम् इडागमः भवति इति कृत्वा लिखित्वा इति अस्ति खलु। तर्हि अत्र अल्वर्णः तकारः अस्ति चेत् तत्र चतुर्भिः प्रकारैः इति उक्तं, तत्र कीदृशप्रकारः भवति? तस्मात् पूर्वं भवति तत्र द्वारा इति एव एकशब्दः तत्र अलः न तत्र आगमः तु पञ्चमी भवेत् खलु। तत्र अलाविधिः इति अपि भवितुमर्हति, यतोहि तत्र वल् वर्णः अस्ति, तेन विधिः भवति, अलः इति न भवति। अत्र उक्तवती खलु अलाविधिः इत्युक्ते पूर्वमपि नास्ति परमपि नास्ति इति, अत्र तु पूर्वमस्ति खलु। इत्युक्ते यत्र कुत्रापि इति अपि अर्थे भवति इति चिन्तितवती अहं, पूर्वं वा परं वा इति अपि नास्ति इति उक्तं खलु। अस्तु, पूर्वम् इति नास्ति, परम् इति नास्ति, स्वयं स्थानी अपि नास्ति, कथञ्चित् अन्यरीत्या निमित्तम्। अस्तु, अतः अत्र अलाविधिः नास्ति। सत्यं। तर्हि इदानीं षष्ठी तत्पुरुषः, पञ्चमी तत्पुरुषः, सप्तमी एतेषु कः भवितुमर्हति? षष्ठी नास्ति, यतोहि स्थानिनि न भवति आगमः। अपि च तृतीया किमस्ति तत्र अलः विधिः, पञ्चमी। षष्ठी नास्ति, पञ्चमी अस्ति वा अलः विधिः, तस्मात् विधिः इति अस्ति वा, ता इति वल् इति वर्णात् विधिः अस्ति वा? अस्ति। कथमस्ति? तकारस्य अनन्तरमस्ति वा विधिः? परकार्यमस्ति वा? अस्तु, अर्थे तादृशं भवति, किन्तु पञ्चमी अस्ति चेत् परकार्यं भवति, तदपि नास्ति। अस्तु, सप्तमी अस्ति वा? सप्तमी इत्युक्ते तत्र पूर्वकार्यं परनिमित्तं अस्ति। तर्हि तत्र सप्तमी अलिविधिः अस्ति तत्र। तत्र आर्धधातुकसेट् वलादेः इति सूत्रे किम् उक्तं? वलादेः इत्यस्य विभक्तिः का? तर्हि तत्र वलादेः आदेः, तत्र आदेः इति तु तत्र सप्तमी तु नास्ति, आर्धधातुकस्य इट् भवति, वल् आदेः पञ्चमी भवति वा? तत्र पञ्चमी परकार्यं पूर्वनिमित्तं भवति। इत्युक्ते अत्र पश्यतु, अत्र वस्तुतः यथा तत्र भवन्तः उक्तवन्तः सप्तमी तत्पुरुषसमासः, यतोहि पूर्वकार्यम् इति तथा अस्ति इति। अत्र वस्तुतः तादृशमपि नास्ति, यतोहि तत्र आगमः प्रतिध्वनिः इत्युक्ते आगमः अस्ति खलु। आगमः अस्ति चेत् षष्टिरूपेण एव भवति, परन्तु स्थाने अपि नास्ति खलु। आर्धधातुकस्य इड्, वलादेः आर्धधातुकस्य इति षष्ठी एव अस्ति, परन्तु स्थाने नास्ति, तत्र आगमस्य विषये स्थाने नास्ति। अतः अत्र अलः विधिः इत्युक्ते साक्षात् स्थानी इत्यपि नास्ति, कदाचित् स्थानी भवति, कदाचित् स्थानी अपि न भवति। इत्युक्ते तत्र तस्य आगमः इति कृत्वा तथा अपि भवितुम् अर्हति, परन्तु एवं रीत्या चिन्तनीयं। स्थानिनि कश्चन अल्वर्णः अस्ति, तस्य स्थाने साक्षात् कार्यं वा, तस्मात् पूर्वं कार्यं वा, तस्मात् परं कार्यं वा, अथवा तस्य द्वारा कथञ्चित् कार्यं वा इति अस्ति चिन्तनम्। इत्युक्ते तत्र अलिविधिः अपि भवति, अलः विधिः अपि इति वा भगिनि? एकस्मिन्नेव न, भिन्नभिन्न उदाहरणेषु कथञ्चित् तत्र अलाविधिः भवितुमर्हति, अलिविधिः भवितुमर्हति, अलः विधिः भवितुमर्हति। तत् कथम् इति वयम् उदाहरणं पश्यामः, तदानीं स्पष्टता भवति। अस्तु, इत्युक्ते आर्धधातुकस्य इट् वलादेः इत्यत्र तु अलिविधिः वा अथवा अलः विधिः स्थाने नास्ति, परन्तु षष्ठी तत्पुरुषसमासः एव, परन्तु स्थाने नास्ति। तत्र आगमः इति कृत्वा तस्मात् पूर्वं वा परं वा भवति। अस्तु, अवगतं भगिनि। अस्तु, समीचीनं। तर्हि इदानीं तत्र तृतीया तत्पुरुषसमासः इति चेत्
अल्वर्णः स्थानिनि अस्ति परन्तु तस्मात् पूर्वं वा परं वा नास्ति परन्तु कथञ्चित् कार्यं साध्यते अनेन ओके तत्र इदानीं तत्र उदाहरणं वयं पश्यामः तत्र किं विजयलक्ष्मी भगिनी पठतु व्यूढोरस्केन इति पदम् विग्रहवाक्यमस्ति व्यूढम् उरो यस्य इति कृत्वा बहुव्रीहिसमासः अस्य पदस्य व्युत्पत्त्यर्थं समासप्रक्रियायां व्यूढं योगः उरः प्रातिपदिकसंज्ञा सुपः लुक् व्यूढ प्लस् उरस् उरः प्रभृतिभ्यः कप् इत्यनेन उरः प्रभृत्यन्तात् बहुव्रीहेः कप् प्रत्ययः व्यूढ योगः उरस् योगः क आद्गुणः इत्यनेन गुणः व्यूढोरस् क पदान्तसकारस्य ऋत्वविसर्गौ व्यूढोरः योगः क सोपदादौ इत्यनेन पदान्ते विसर्गस्य पाशकल्प काम्य इत्येषु परेषु सकारादेशः व्यूढोरस्क इति शब्दः तृतीयविभक्तेः एकवचनविवक्षायां ता प्रत्ययः तस्य स्थाने च इन आदेशः तदा गुणः व्यूढोरस्केन अत्पुप्वाङ्नुं यवायेति इत्यनेन नत्वं स्यात् यतोहि रेफः इति निमित्तं वर्तते अतः अग्रे नकारः अपि अस्ति मध्ये स्थितः सकारः नत्वं प्रति बाधा किन्तु स च सकारः विसर्गस्थाने आगतः विसर्गः अयोगवाह्येषु अन्यतमः इति कृत्वा अस् प्रत्याहारे परिगण्यते अनेन च सकारे स्थानिवत् भावं कृत्वा अत् प्रत्याहारे स्वीक्रियते चेत् नत्वं भवेत् परन्तु अत्र विसर्जनीयः अल् वर्णः तस्य च कारणेन नत्वं भविष्यति अतः अलाविधिः इत्यनेन सकारे स्थानिवद्भावो न भवति नत्वं च साधितं व्यूढोरस्केन इति पदम् किं अभवत् भगिनि व्यूढोरस्केन इति पदमस्ति पदस्य विग्रहवाक्यम् अस्ति व्यूढम् उरः यस्य इति बहुव्रीहिसमासः अत्र व्युत्पत्त्यर्थं समासप्रक्रियायां किं भवति इति व्यूढम् इति पदं तेन सह उरः इति योजनेन प्रातिपदिकसंज्ञा अस्ति सुपः लुक् भवति किमर्थं भगिनी अत्र सुपः लुक् भवति समासप्रक्रियायां विभक्तिप्रत्ययानां लोपः भवति खलु सुपोधातु प्रातिपदिकयोः सुपोधातु अत्र प्रातिपदिकसंज्ञा अस्ति सुपोधातु प्रातिपदिकयोः इति सुप् लुक् भवति अतः व्यूढ योगः उरस् इति स्थिते सूत्रम् अस्ति उरः प्रभृतिभ्यः कप् इति सूत्रेण उरः प्रभृत्यन्तात् बहुव्रीहेः कप् प्रत्ययः उरः शब्दात् आरभ्य कस्यचित् सूत्रपर्यन्तं कप् प्रत्यय इति विधीयते अत्र उरः इति
उरस् इति अस्ति, अतः उरः प्रभृत्यन्तात् बहुव्रीहेः कप् प्रत्ययः भवति इति सूत्रस्य अर्थः। अतः कप् प्रत्यये पकारः हलन्त्यम् इत्यनेन अपगच्छति, क इत्येव अवशिष्यते। अतः व्यूढयोगः उरस् योगः क इति भवति। व्यूढ आद्गुणः इत्यनेन गुणः भवति, व्यूढोरस्कः। व्यूढ इत्यत्र अकारः अस्ति, उरस् इत्यत्र उकारः, अतः आद्गुणः इत्यनेन व्यूढोरस् योगः क इति भवति। अत्र पदान्ते सकारः अस्ति, ससजुषोरुः इत्यनेन ऋत्वं भवति। अनन्तरं विसर्जनीयस्य किं सूत्रं किं विसर्जनीयस्य सः विसर्जनीयस्य सः खरवसानयोर्विसर्जनीयः इत्यनेन रेफस्य विसर्गः भवति। अतः व्यूढोरः योगः इति भवति। अनन्तरं सूत्रम् एकक्षणं भगिनि, एकक्षणम्। अत्र एतावता यद् उक्तं तत् सर्वैः बुद्धं वा इति एकवारं पश्यामः। बहु सम्यक्। तत्र व्यूढोरस्कः इत्युक्ते ब्राड् चेस्टेड् इत्यर्थः। somebody who has a broad chest. रामः व्यूढोरस्कः। somebody who has a broad chest. so अत्र बहुव्रीहिसमासः अस्ति। रामः इति विशेष्यम् इति स्वीकरोतु। व्यूढम् उरः यस्य सः रामः, व्यूढोरस्कः रामः। तर्हि व्यूढोरस्कः इति शब्दस्य व्युत्पत्तिः कथं भवति समासप्रसङ्गे इति वयं पश्यामः चेत् तत्र व्यूढम् अपि च उरः इत्यत्र व्यूढयोगः अम् द्वितीयविभक्त्यन्तं। व्यूढ इति शब्दः पुल्लिङ्गे अस्ति वा नपुंसकलिङ्गे अस्ति वा? व्यूढशब्दः नपुंसकलिङ्गे तत्र ऋषुलिङ्गेषु अपि उरस् नपुंसकलिङ्गे अस्ति। व्यूढः इति त्रिशुलिङ्गेषु अपि अस्ति। अरेञ्ज्ड् इति। अस्तु, एकक्षणम्। अस्तु, तर्हि इदानीं तत्र किं वक्तव्यम् इति चेत् समासप्रक्रियायां व्यूढयोगः अम् योगः उरयोगः सु अथवा तत्र व्यूढयोगः तत्रापि प्रथमविभक्तौ सु इति प्रत्ययः एव अस्ति इति चिन्तयतु। व्यूढम् उरः नपुंसकलिङ्गे अस्ति इति कृत्वा व्यूढम् उरः। व्यूढम् इति तत्र विशेषणम् अस्ति उरः इत्यस्य। व्यूढम् इति पदस्य तप्रत्ययः अस्ति खलु। तप्रत्ययः धातुः ऊह इति धातुः खलु। ऊह धातुः वि उपसर्गपूर्वक वह धातु। वि उपसर्गपूर्वक वह धातुः वा ऊह इति धातुः वा? वह धातुः वा? वह धातुः। वह धातुः। अस्तु, तर्हि तत्र वि उपसर्गपूर्वक वह योगः तप्रत्ययः। तर्हि व्यूढ इति शब्दः विशेषणम् अस्ति। अतः व्यूढम् इति पुल्लिङ्ग अस्ति। व्यूढयोगः सुप्रत्ययः, उरस् योगः सुप्रत्ययः। समासे तत्र विभक्तिप्रत्ययानां लोपः भवति प्रक्रियायाम्। अतः तत्र यद् मया इदानीम् उक्तं तदेव अलौकिकविग्रहवाक्यम् अस्ति। व्यूढयोगः सु उरस् योगः सु इति अस्ति। तत्र सु इति प्रत्ययस्य लोपः भवति उभयत्र। पदद्वयं वर्तते, द्वयोः अपि विभक्तिप्रत्ययस्य लोपः। व्यूढयोगः उर इति उरस् इति अस्ति।
व्यूढयोगः उरस् तत्र वयं सन्धिं कुर्मः चेत् व्यूढोरस् इति भवति व्यूढोरस् इदानीं तत्र समासप्रसङ्गे तत्र कप् इति समासान्तप्रत्ययः भवति कप् इति समासान्तप्रत्ययः भवति अतः व्यूढोरस्क इति भवति व्यूढोरस्क इदानीं व्यूढोरस्क इति प्रातिपदिकं सिद्धमस्ति व्यूढोरस्क इति प्रातिपदिकं सिद्धमस्ति तस्मात् वयं सुप्रत्ययं योजयामः चेत् व्यूढोरस्कयोगः सु इति प्रत्ययः तर्हि व्यूढोरस्कयोगः सु इति वयं योजयामः चेत् तत्र सु इति प्रत्यये सकारः अवशिष्यते तत्र ससजुषोरुः अनन्तरं करवसानयोः विसर्जनीयः इत्यनेन व्यूढोरस्कः इति व्यूढोरस्कः इति लभ्यते इदानीं तत्र व्यूढोरस् इत्यत्र व्यूढोरस् इत्यत्र यत् पदमस्ति तत्र क इति प्रत्ययः कप् प्रत्ययः यदा भवति तत्रापि सन्धिः अस्ति इत्युक्ते समासे सन्धिः नित्यः समासे सन्धिः नित्यः इदानीं व्यूढयोगः उरस् इत्यत्र व्यूढोरस् इति अस्ति व्यूढोरस् तदनन्तरं क इति प्रत्ययं योजयामः इदानीं व्यूढोरस् इत्यत्र अत्र तत्र किं कार्यं भवितुम् अर्हति इति चेत् तत्र ऋत्वविसर्गौ कृत्वा व्यूढोरः योगः क इति स्थितिः अस्ति ऋत्वविसर्गौ कृत्वा एतावत्पर्यन्तम् अवगतं वा तत्र व्यूढोरस् योगः क इति स्थिते व्यूढोरस् इत्यस्य पदान्तसकारस्य इति उक्तमस्ति व्यूढोरस् इत्यस्य पदत्वम् अस्ति अतः कप् इति प्रत्ययः तद्धितप्रत्ययः वा तद्धितप्रत्ययः अस्तु तद्धितप्रत्ययः तर्हि इदानीं व्यूढोरः योगः क इति प्रसङ्गे किं किं सूत्रं प्रसक्तमस्ति कुप्वो कपौ च तस्मात् पूर्वं विसर्जनीयस्य सः इति भवति तत्र विसर्जनीयस्य सः इति एकं सूत्रं कुप्वो कपौ च इति सूत्रं कुप्वो कपौ च इत्यनेन किं भवति विसर्गस्य अर्धविसर्गसदृशः अथवा विसर्गादेशः अथवा विसर्गादेशः इति अस्ति इदानीं ततः अग्रे इतोपि एकं सूत्रमस्ति सोपदादौ इति तत् पठतु सोपदादौ इत्यनेन पदान्ते विसर्गस्य पाशकल्पक काम्य इत्येषु परेषु सकारादेशः व्यूढोरस्क इति शब्दः अतः अत्र क इति अस्ति सूत्रे अपि सोपदादौ सो अपदादौ इति सूत्रे पाश कल्प क काम्य इत्येतेषु परेषु विसर्गस्य सकारादेशो भवति अतः व्यूढोरः योगः क इत्यत्र विसर्गस्य नित्यं सकारादेशः भवति अतः व्यूढोरस्क इति एव भवति अत्र कुप्वो कपौ च इत्यस्य प्रसक्तिः नास्ति सो अपदादौ इति सूत्रात् तद्बाधितं भवति इत्यस्य प्रसक्तिः अस्ति परन्तु बाधितम् अस्ति सुपदादौ इत्यनेन बाधितमस्ति अतः इदानीं क इति पदान्तविसर्गस्य क इत्येषु परेषु सकारादेशः भवति अतः व्यूढोरः योगः क इत्यत्र विसर्गस्य सकारादेशः अतः व्यूढोरस्क इति शब्दः लब्धः एतावत् अवगतं वा प्रक्रिया अस्तु समीचीनं भगिनी धन्यवादः इदानीम् अग्रे अनिमा भगिनी अग्रे वदतु तृतीया विभक्तेः तदारभ्य किल आम् आम्
तृतीयाविभक्तेः एकवचनविवक्षायां टा प्रत्ययः तस्य स्थाने च इन आदेशः तदा गुणः व्यूढोरस्केन अनन्तरम् अट्कुप् वाङ्नुं व्यवायेऽपि इत्यनेन णत्वं स्यात् यतोहि रेफः इति निमित्तं वर्तते ततः अग्रे नकारः अपि अस्ति मध्ये स्थितः सकारः णत्वं प्रति बाधा किन्तु स च सकारः विसर्गस्थाने आगतः। अस्तु इदानीं सुबन्तप्रक्रियायां टा प्रत्ययः अस्ति तस्य योजनेन इन आदेशः भवति टा इत्यस्मिन् स्थाने इन आदेशः भवति अतः केन सूत्रेण टाङसिनसामिनात्स्याः व्यूढोरस्क योगः तृतीयविभक्तौ व्यूढोरस्क योगः टा इति प्रत्ययः तृतीयविभक्तौ टा प्रत्ययस्य स्थाने इन इति आदेशः भवति यथा तत्र रामेण तत्र इन इति श्रूयते खलु एवम् अत्रापि इन इति आदेशः भवति टा प्रत्ययस्य व्यूढोरस्क योगः इन तत्र किं सन्धिकार्यं कृत्वा व्यूढोरस्केन इति अस्ति। इदानीं व्यूढोरस्केन इत्यत्र नत्वस्य निमित्तं किम् अट् अथवा कवर्गः पवर्गः आङ् अथवा निमित्तं तु रेपः खलु रसाभ्यां नोणः इति तत्र साक्षात् रेपस्य अनन्तरं नकारः नास्ति इति कृत्वा रसाभ्यां नोणः इति नास्ति अत्र अट्कुप्वाङ् नुं व्यवाये अपि इत्यनेन साधयितुं शक्नुमः वा इति प्रश्नः। इदानीं निमित्तकार्ययोः मध्ये किं किं के वर्णाः सन्ति रेपः अस्ति सकारः अस्ति ककारः अस्ति एकारः अस्ति तत्र के वर्णाः अट्कुप्वाङ् मध्ये सन्ति सकारः नास्ति परन्तु ककारम् अस्ति यतः कुप् इति अस्ति तत्र ककारं प्रश्नः नास्ति एकारम् अट् इत्यस्मिन् अस्ति अतः तस्यापि कापि बाधा नास्ति परन्तु सकारस्य तु बाधा भवत्येव सकारः तु अट्कुप्वाङ् नुं व्यवायेपि इत्यस्मिन् नास्ति सकारः इति कृत्वा तत्र णत्वं न स्यात् खलु अट्कुप्वाङ् इति साक्षात् प्रसक्तिः नास्ति यतोहि सकारः मध्ये व्यवधानम् अस्ति अतः णत्वमेव न स्यात् परन्तु अत्र यथा अस्माभिः पूर्वं दृष्टम् आर्धधातुकसेट् बलादेः इति सूत्रं ल्यबादेशे साक्षात् प्रसक्तं नास्ति परन्तु स्थानिवद्भावेन प्रसक्तं भवितुम् अर्हति वा इति अत्रापि प्रश्नः। अत्र स्थानिकः नकारः नकारस्य नत्वं भवति इति किल भगिनि नकारस्य न अत्र स्थानि तत्र स्थानि कस्य सूत्रस्य विषये चिन्तनं कुर्मः अत्र नत्वं कुत्र भवति इति विषयः नास्ति अत्र सकारः नत्वस्य विषये स्थानि कः आदेशः कः इति नास्ति यथा मया पूर्वम् उक्तम् आर्धधातुकसेट् बलादेः इति सूत्रस्य स्थानि कः आदेशः कः इति चिन्तनं तत्र न कुर्मः एवम् अत्र अट्कुप्वाङ् नुं व्यवाये अपि इत्यत्र स्थानि कः इति विषयः नास्ति अत्र अस्माकं विषयः अस्ति सकारः मध्ये अस्ति सकारे स्थानिवद्भावेन कथञ्चित् अट्कुप्वाङ् नुं व्यवाये अपि इति सूत्रं प्रवर्तयितुं शक्नुमः न वा इत्येव प्रश्नः। तर्हि सकारः कथम् आगतः इति प्रश्नः। सकारः कथम् आगतः सोपदादौ इत्यनेन मूले कः वर्णः आसीत् स्थानिकः विसर्गस्य स्थाने व्यूढोरः इत्यत्र यः विसर्गः अस्ति व्यूढोरः योगः क इत्यत्र यः विसर्गः अस्ति सः एव स्थानी अस्ति मूलस्थानी तस्य स्थाने
प्रथमकाले स्थानी अस्ति विसर्गः, द्वितीयकाले आदेशः कः? सकारः। केन सूत्रेण? सोपदादौ। सोपदादौ इत्यनेन द्वितीयकाले आदेशः अस्ति सकारः, विसर्गस्य स्थाने सकारादेशः। अस्तु, इदानीं तृतीयकाले विधिसूत्रं किम्? तदानीम् अट्कुप्वाङ् व्यवाये अपि। अट्कुप्वाङ् व्यवाये अपि इति सूत्रं। तर्हि इदानीम् अत्र अट्कुप्वाङ् व्यवाये अपि इति सूत्रस्य निमित्तं किम्? रेपः निमित्तं। मध्ये अन्यानि अपि निमित्तानि सन्ति खलु? मध्ये अट्कुप्वाङ् इति अस्ति चेत्, नुम् अस्ति चेदपि कार्यं भवति खलु? कार्यनिमित्तयोः एते वर्णाः सन्ति चेत् कार्यं भवति। तर्हि इदानीम् अट् प्रत्याहारे विसर्गस्य गणना वर्तते। अट् प्रत्याहारे विसर्गस्य गणना वर्तते। अट् प्रत्याहारे विसर्गस्य गणना वर्तते इति कृत्वा अत्र स्थानी अस्ति विसर्गः, आदेशः अस्ति सकारः, अतः स्थानिनि यः विसर्गत्वम् अस्ति सः आदेशे अध्यारोपयितुं शक्नुमः वा न वा इति प्रश्नः। यदि शक्नुमः तर्हि तत्र नत्वं भवेत्, यदि न शक्नुमः तदानीं नत्वं न भवेत्। कदा न शक्नुमः? यदा अट्कुप्वाङ् नुम् व्यवाये अपि इति सूत्रम् अल् विधिः अस्ति तदानीं न शक्नुमः। अत्र अट्कुप्वाङ् नुम् व्यवाये अपि इति अल् विधिः अस्ति वा न वा? आम् अस्ति। कथमस्ति? तत्र अक्षरम् एतावत् अट् अस्ति, ककारम् अस्ति, तादृशमस्ति किल? अपि च णत्वम् अपि तत्र नकारस्य णकारः तदपि तत्र अल्वर्णम् आश्रित्य एव कार्यं खलु? आम् आम् आम्। इति कृत्वा स्थानिनि यः अल्वर्णः अस्ति विसर्गः, तं वर्णम् आश्रित्य अट्कुप्वाङ् नुम् व्यवाये अपि इति प्रवर्तते वा न वा? न प्रवर्तते इति चिन्तयामि, यतः इदानीं सकारम् अभवत् किल? न, स्थानिनि यः विसर्गः अस्ति सः विसर्गः यदा आदेशे अध्यारोपयामः तदानीम् अट्कुप्वाङ् नुम् व्यवाये इति प्रवर्तते वा न वा? तदानीं प्रवर्तते। इत्युक्ते तृतीयकाले यः विधिसूत्रम् अस्ति अट्कुप्वाङ् नुम् व्यवाये अपि इति सूत्रं, तृतीयकाले यत् विधिसूत्रम् अस्ति तस्मिन् यानि निमित्तानि सन्ति तेषु निमित्तेषु कश्चन अल् वर्णः स्थानिनि अस्ति, सः वर्णः आदेशे नास्ति। एवमस्ति वा न वा? एवमस्ति। अस्ति खलु? तत्र अट् प्रत्याहारे विसर्गः इति निमित्तं वर्तते, तादृशनिमित्तं स्थानिनि तत्र विसर्गः अस्ति, व्यूढोरः इति स्थानिनि विसर्गः अस्ति, सः विसर्गः आदेशे नास्ति, यतोहि आदेशे सकारादेशः जातः। अतः तत्र विधिसूत्रे विसर्गत्वम् अपेक्षितं, तादृशविसर्गत्वं स्थानिनि एव अस्ति, आदेशे नास्ति। तर्हि अत्र अध्यारोपयितुं शक्नुमः वा न वा इति चेत् न शक्नुमः, यतोहि विसर्गत्वम् अल्वर्णः अस्ति। अट् प्रत्याहारे गणना कृता इति कृत्वा अल्वर्णः अस्ति। अट्कुप्वाङ् नुम् व्यवाये इति सूत्रम् अलाश्रितविधिः अस्ति इति कृत्वा णत्वं न भवति। तत्र अलाविधिः इति किमर्थम् उक्तम्? कुत्रापि भवतु, पूर्वं वा स्थाने वा परम् इति नास्ति। अत्र यत्र नकारम् अस्ति तस्य पूर्वम् इति किमपि नास्ति। न, अत्र अल्वर्णः कः? अल्वर्णः सकार विसर्गम्। अल्वर्णः अस्ति, विसर्गः अस्ति, व्यूढोरः इत्यत्र यः विसर्गः सः एव अल्वर्णः। तर्हि कार्यं कुत्र? कार्यं बहु दूरे अस्ति, ककारम् इकारं तदनन्तरं भवति। कार्यं तु नत्वं, व्यूढोरः इति विसर्गः एव अल्वर्णः, कार्यम् इति तु व्यूढोरस्केन इत्यत्र नकारस्य णत्वं,
तत्र विसर्गस्य अनन्तरं ककारः एकारः तदनन्तरं नकारः अस्ति, अतः पूर्वं वा परं वा नास्ति, अल्वर्णात् पूर्वमपि नास्ति परमपि नास्ति स्थानि अपि नास्ति, परन्तु अल्वर्णः कथञ्चित् दूरं भूत्वा कार्यं साधयति। तर्हि विसर्गः यः अल्वर्णः स्थानिनि वर्तते, आदेशे नास्ति परन्तु दूरम् अस्ति, णत्वं यत्र भवति तस्मात् दूरम् अस्ति, अतः तत्र अलाविधिः अस्ति, अतः अत्र स्थानिवद्भावः न भवति, णत्वं बाधितम् अस्ति, स्थानिवद्भावः न भवति, अतः व्यूढोरस्केन इत्येव पदम्। अस्तु, इदानीं मीना भगिनी वदतु, किम् अवगतं वा? धन्यवादः। धन्यवादः। मीना भगिनी अस्ति वा? वदामि, अवगतं भगिनि। किमर्थं विसर्गः एव तत्र स्थानि भवति, किमर्थं सकारः नास्ति इति? सो अपदादौ इति सूत्रेण सकारः भवति, तत्र किमर्थं विसर्गम् इति उक्तवती? तत्र विसर्गः न, इदानीं भवती किं वदति इति, विसर्ग स्थानि भवती किं वदति? स्थानि कः भवत्याः मनसि? व्यूढोरस्क व्यूढोरस्केन इति उक्तं तत्र। तत्र स्थानि सकारः किल? तर्हि आदेशः कः? स्थानि सकारः अस्ति चेत् इदानीं कालत्रयं वक्तव्यं। यदि स्थानि सकारः तर्हि आदेशः कः? सकारस्य स्थाने कः आदेशः? सकारः नास्ति तत्र। सकारः आदेशः भवति विसर्गस्य स्थाने। अतः स्थानि विसर्गः खलु। प्रथमकाले स्थानि अस्ति विसर्गः, तस्य स्थाने सकारादेशः जातः सोपदादौ इति सूत्रेण। इदानीं तृतीयकाले अट्कुप्वाङ् नुं व्यवायेपि इति सूत्रम्। तत्र सकारः आगतः, तत्र तदेव द्वितीयकालः अस्ति वा जातः? तत्र सकारः जातः इति द्वितीयकाले अभवत्, आदेशः अभवत्। तदनन्तरं तृतीयकाले विधिः अस्ति, अट्कुभ्यां व्यायेपि इति सूत्रः अस्ति। तत्र अल् वर्णः अस्ति, अट्कुभ्यां निमित्तम् अस्ति, अट् प्रत्याहारे अस्ति, कु अस्ति, आङ् अस्ति, तत्र अल् वर्णनिमित्तम् अस्ति तत्र सूत्रे। परन्तु स्थानि तत्र स्थानिनि अस्ति खलु सः अल्वर्णः। अल्वर्णः कः? अट्कुप्वाङ् नुं व्यवाये अपि इति सूत्रं प्रवर्तयितुं किम् अपेक्षितम् अस्ति? व्यूढोरस्केन इत्यत्र किम् अपेक्षितम्? नत्वम् अपेक्षितं तत्र। न नत्वम् अपेक्षितम् इति अस्ति, परन्तु नत्वं कर्तुं किम् अपेक्षितं तत्र? रेपः न, रेपः तु अस्ति, परन्तु अत्र मध्ये व्यवधानम् अस्ति खलु। अत्र अस्माभिः उक्तं खलु सकारः मध्ये अस्ति। व्यवधानम् अस्ति चेदपि नत्वं भवति इति उक्तं तत्र। व्यवधानेषु सकारः भवितुम् अर्हति वा न वा? सकारः न अर्हति, सकारः भवितुं न अर्हति। तर्हि व्यूढोरस्केन इत्यत्र सकारः वर्तते इति कृत्वा नत्वं न भवति, परन्तु विसर्गः तु अट् प्रत्याहारे अस्ति। यदि अत्र व्यूढोरस्केन इति नास्ति, व्यूढोरहकेन इति अस्ति चेत् तदानीं नत्वं भवति वा न वा? व्यूढोरहकेन तत्र नत्वं भवति। तदेव इदानीं प्रश्नः। स्थानी विसर्गः अस्ति, तस्य स्थाने सकारः अस्ति, तर्हि विसर्गत्वम् अध्यारोपयितुं शक्नुमः वा न वा? यदि शक्नुमः
तदानीम् अट्कुप्वाङ् न्युम् व्यवाये अपि इत्यनेन नत्वं भवति द्यूडोरस्केण इति भवेत्। परन्तु अत्र किं वयं वदामः इति चेत् विसर्गः अल्वर्णः अस्ति, अतः अलाश्रितधर्मं वयम् अध्यारोपयितुं न शक्नुमः इति कृत्वा अट्कुप्वाङ् न्युम् व्यवाये अपि इति सूत्रम् अल् विधिः इति कृत्वा तत् कार्यं न भवति। इदानीम् अलाविधिः इति किमर्थमिति इत्युक्ते तत्र दूरात् भवति, तद् निमित्तं अग्रे नास्ति, दूरात्। कः अत्र किं भगिनि? अल्वर्णः कः? अल्वर्णः तत्र अट्कुप्यां तत्र आङ् अल्वर्णः कः? अल्वर्णः स्थानी भवेत्। अलाविधिः अलः विधिः सर्वत्र यः अल्वर्णः इति वयं वदामः सः अल्वर्णः स्थानिनी एव भवेत्। तर्हि अत्र अल्वर्णः कः? रेपः न, विसर्गः। स्थानी विसर्गः खलु, अतः विसर्गः एव अल्वर्णः। विसर्गात् अनन्तरं कुत्रचित् दूरे णत्वं स्यात् इति कृत्वा अलाविधिः। विसर्गस्य पूर्वमपि कार्यं नास्ति, परमपि कार्यं नास्ति, परन्तु विसर्गस्य स्थाने कार्यं नास्ति, परन्तु दूरे अस्ति, व्यवधानं मध्ये बहु अस्ति। बहु अस्ति चेदपि साधारणतया नकारः भवति, परन्तु इदानीं तत्र अल्वर्णः स्थानी नास्ति, स्थानिवर्णः नास्ति, अपि च आदेशः वर्णः नास्ति वा? आदेशः अपि नास्ति। आम्, अल्वर्णः इदानीम् अल्वर्णस्य स्थाने कार्यं, विसर्गस्य स्थाने नत्वं नास्ति, विसर्गात् पूर्वमपि नत्वं नास्ति, विसर्गस्य अनन्तरमपि नत्वं नास्ति, परन्तु विसर्गात् दूरम् अस्ति। विसर्गस्य अनन्तरं ककारः अस्ति, अनन्तरम् एकारः अस्ति, तदनन्तरं नकारः, वर्णद्वयं वर्तते इति कृत्वा अलाविधिः। अत्र अहं किं वदामि इति चेत् अत्र पुनः एकवारं कृपया पुनः पठन्तु, ध्वनिमुद्रणं शृण्वन्तु, इतः अग्रे सरामः। तत्र उमा भगिनी, अरुणा भगिनी, विनय महोदय अवगतं वा? अहम् अवगतं, परन्तु अग्रे पठामि। अहम् अपि जानामि व्यूढोरस्केन सदृश एक अन्य उदाहरणम् अपि अस्ति। तत्रापि वक्षः स्थाने आधारणम् अस्ति, परन्तु अत्र बहु इत्युक्ते महोदय अत्र किम् अस्ति इति चेत् अत्र बहूनि सोपानानि सन्ति, तत्र सर्वाणि सोपानानि वयं पश्यामः चेत् भ्रमः भवति। अतः तत् सर्वं त्यजतु, सर्वं त्यक्त्वा व्यूढोरः योगः क इति अस्ति इति चिन्तयतु। विसर्गः अस्ति, तस्य स्थाने केनचित् सूत्रेण सकारः जायते, तर्हि व्यूढोरस्केन, व्यूढोरहकेन, व्यूढोरस्केन इति अस्ति। इदानीं तत्र नत्वं भवति वा न वा? अट्कुप्वाङ् व्यवाये इति नत्वं भवति न वा इति चेत् स्थानी अस्ति विसर्गः, आदेशः अस्ति सकारः, स्थानिनि यः विसर्गत्वं सः अल्धर्मः अस्ति, अतः आदेशे अध्यारोपयितुं न शक्नुमः, अतः अट्कुप्वाङ् नुम् व्यवाये इति कार्यं न करोति। तावदेव अत्र अस्ति, अन्यत् किमपि नास्ति। केवल एक प्रश्नः अस्ति, क सम्बन्धे क अस्ति, तद्धित् प्रत्ययः अस्ति, परन्तु अत्र तद्धित् प्रत्ययः आदेशः कथं भवति अहं न जानामि। आदेशः नास्ति, कप्रत्ययस्य विधानम्, आदेशः नास्ति। आदेशः तु अत्र स्थानी अस्ति विसर्गः, आदेशः अस्ति सकारः, तावदेव। कप्रत्ययस्य विधानं, तद्धित् प्रत्ययस्य विधानं।
विधानम् अस्ति। तर्हि आदेशः कः भवति? स्थानितविसर्ग भवति। स्थानिविसर्गः, आदेशः सकारः। विसर्गस्य स्थाने सोपदादौ इति सूत्रेण सकारादेशः। सोपदादौ पाशुकल्पसाम्येषु परेषु सकारादि। धन्यवादः। अस्तु, तर्हि इदानीम् उषा भगिनी भवती अवगतवती इति चिन्तयामि। भगिनि वदामि सर्वेषां इदानीं समयः अतीतः भगिनि। समयः बहु अतीतः। अग्रिमसप्ताहे पुनः एकवारं परिशीलयामः, तदानीं भवती अवश्यं वदतु। इदानीं स्थगनं कुर्मः, विलम्बः जातः इति कृत्वा। अवगतं खलु? धन्यवादः भगिनि। तर्हि समीचीनं भगिनि, अत्र स्थगनं कुर्मः। धन्यवादः, नमस्कारः। धन्यवादः भगिनि, नमस्कारः। धन्यवादः, नमस्कारः। धन्यवादः भगिनि। धन्यवादः।